श्रीमन्महागणाधिपतये नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। लक्ष्मीनारायणाभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचीपुरन्दराभ्यां नमः। उमामहेश्वराभ्यां नमः। आदित्यादि नवग्रहदेवताभ्यो नमः। एतत् कर्म प्रधान देवताभ्यो नमः। श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाः राजराजेश्वरी अद्यशक्ति कुलस्वामिनी कुलदेवताभ्यो नमः। मातृभ्यो नमः। पितृभ्यो नमः। गुरुभ्यो नमः। परमगुरुभ्यो नमः। परमेष्टि गुरुभ्यो नमः। परात्परगुरुभ्यो नमः। गुरु श्रीपाद श्री वल्लभ नरसिंह सरस्वती स्वरूपिणी दत्तात्रेय अवतार सद्गुरु श्री स्वामी समर्थ गुरुपादुकाभ्यो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। आरम्भकाले सुमुहूर्तमस्तु ते भ्रमन्दो भ्रमन्दो। सुमूर्तमक्तो श्रीमन्महागणाधिपते नमः। सुमुखजैकदन्त कपिलो गजकर्णकाः। लम्बोदरस्वविकटो विघ्ननाशो गणाधिपा। सुम्रकेतुर्गणाध्यक्ष बालचन्द्रो गजाननाः। द्वादशैतानि नामानि यः पटे शृणुयादपि। आरम्भे विवाहे च प्रवेशे निर्गमे तदाः। सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शिशिवरणं चतुर्भुजम्। प्रसन्नवदनं ध्यायेत सर्वविघ्नापशान्तये। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके गौरे नारायणे नमोऽस्तु ते। सर्वदा सर्वकारेषु नास्ति तेषां मङ्गलं महा। येषां हृदयस्थो भगवान् मङ्गलो यातन हरे। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव। विद्याबलं बलं तु देवा लक्ष्मीपते तयं स्मरामहे। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयाः। येषामिन्दिवरिष्यामो हृदयस्थो जनार्दनः। विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरं। सरस्वतीं प्रणम्यादो सर्वकार्यार्थसिद्धये। स्मितार्थसिद्धर्थ पूजितो यस्वरासुरेः। सर्वविघ्नहर तस्मै गणाधिपते नमः। सर्वेष्वारम्भकारेषु त्रयश्रीभुवनेश्वराः। श्रेत्तु भुवनेश्वर देवा सिद्धिन्दु जनार्दनः। श्रीमद्भगु श्री अन्यास्ति यन्थो माम् ए जना पर्युपासते। तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। श्री गोविन्द गोविन्द श्री विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञयाः प्रवर्तमानस्य अद्य ब्रह्मणोदिते परार्धे विष्णुपदे श्री श्वेतवारागलभेः वैवस्वतमन्वन्तरे कलियुगे प्रथमचरणे भरतवर्षे भरतखण्डे जम्बूद्वीपे दण्डकारण्ये देशे गोदावर्याः दक्षिणद्रे शालिवानशके बौद्ध अवतारे रामक्षेत्रे राम रामास्मे वर्तमानेन व्यवहारिकचान्द्रमाणेन शुभकृत नाम संवत्सरस्य दक्षिणायने वर्षा ऋतुः श्रावणमासे कृष्णपक्षे अद्य द्वादशम्यां दिदोः अद्य भौम्यमाजरा वासरस्तोः अद्य दिवसनक्षत्रे अद्रा दिवसनक्षत्रे शुभयोगे शुभकर्णे एवं गुणविशिष्टायां शुभतिथोः अस्यां यजमानस्यां गोत्र उच्चारणं गोत्रोद्भवस्यां जन्म नक्षत्रे मकर राशि श्रवण नक्षत्रे मकर राशानां नामधेयस्याम् अस्यां नामधेयस्याम् अस्यां अस्यां दत्तसाही सेवाः समिति अस्यां न सर्वदत्तजनानां स्वामी समर्थभक्तजनानां सहकुटुम्बानां सहपरिवाराणां श्रेयसम्पादनं प्रीत्यर्थं श्री दत्तात्रेय भगवान देवता संपूर्ण अनुग्रह कृपा प्रसाद आशीर्वादम् अस्यां अद्य पिठापु श्री क्षेत्र पिठापुर महापुण्यस्थले सन्निध्यो सद्गुरु श्री स्वामी समर्थ महाराज देवता मूळ चर्म पादुका आगमनपूर्वकम् अस्यां बोलो मम अस्यां श्री क्षेत्र पिठापुरः श्रीपाद श्रीवल्लभ। जन्मस्थान महापुण्यस्थले सन्निध्यो श्री स्वामी समर्थ महाराज देवतः देवतः मूळ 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 चर्म पादुका चर्मपादुका आगमन आत्मन पूर्वक पूर्वक श्री स्वामी समर्थ श्री स्वामी समर्थ महाराज महाराज आगतम आगतम स्वागतम स्वागतम सुस्वागतम सुस्वागतम मम मम आत्मनः आत्मनः श्रुति श्रुति स्मृति स्मृति पुराणोक्त पुराणोक्तो वेदोक्त वेदोक्तो शास्त्रोक्त शास्त्रोक्तो फल फल प्राप्त्यर्थम प्राप्त्यर्थम अस्माकं अस्माकं सहकुटुम्बानां सहकुटुम्बानां सहपरिवाराणां सहपरिवाराणां क्षेम क्षेम स्थैर्य स्थैर्य धैर्य धैर्य विजय विजय आयु आयुः आरोग्य आरोग्यः ऐश्वर्य ऐश्वर्यो प्राप्त्यर्थं प्राप्त्यर्थं मम मम गतजन्म गतजन्म मध्ये मध्ये इह इह जन्म जन्म पर्यंत पर्यन्तो सर्व सर्व कर्म कर्म पाप पाप महापाप महापाप अतिपाप अतिपाप कोपाप कोपाप लघुपाप लघुपाप दुरित दुरित क्षयार्थम क्षयार्थं श्री परमेश्वर श्री परमेश्वर प्रीत्यर्थम प्रीत्यर्थं मम मम धर्म धर्म अर्थ अर्थ काम काम मोक्ष मोक्ष चतुर्विध चतुर्विध पुरुषार्थ पुरुषार्थ फल फल सिद्ध्यर्थम सिद्ध्यर्थं मम मम अस्मिन् अस्मिन् गृहे गृहे चिरकाल चिरकाल सुख सुख शांती शांति समाधान समाधान धनधान्य धनधान्य ऐष्ट ऐष्ट ऐश्वर्य ऐश्वर्य गजांत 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 धनलक्ष्मी धनलक्ष्मी प्राप्त्यर्थम प्राप्त्यर्थं मम मम अस्मिन् अस्मिन् गृहे गृहे चिरकाल चिरकाल सुखशांती सुखशांति समाधान समाधान धनधान्य धनधान्य ऐश्वर्य ऐश्वर्य प्राप्त्यर्थम प्राप्त्यर्थं मम मम जन्मकुण्डल्यां जन्मकुण्डल्यां सूचित सूचितो प्रथम प्रथम चतुर्थ चतुर्थ षष्ठम षष्ठम अष्टम अष्टम एकादश एकादश द्वादश द्वादश सर्व सर्व अरिष्ट अरिष्ट क्रूर क्रूर पाप पाप नीच नीच ग्रह ग्रह पीडाः पीडः परिहार परिहार दोष दोष निवारण निवारणो पूर्वक पूर्वक एकादश एकादश शुभ शुभ अनंत अनंत पुण्य पुण्य फल फल प्राप्त्यर्थम प्राप्त्यर्थम आदित्यादि आदित्यादि नवग्रह नवग्रह देवता देवतां अनुकूलता अनुकूलतां प्राप्त्यर्थम प्राप्त्यर्थं मम मम शरीरस्य शरीरस्य उत्पत्ति उत्पत्ति उत्पन्न उत्पन्न कप कोप वात वाप पित्त पित्त पित्य शरीरपीडा शरीरपीडः समूळ समूल सर्व सर्व व्याधी व्याधि दोष दोष निवारण निवारणो पूर्वक पूर्वक मम मम उत्तम उत्तम वज्रवत वज्रवत धडकायता दृढायत स्वास्थ्य स्वास्थ्य दीर्घायुष्य दीर्घायुष्य निरामय निरामय आरोग्य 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 प्राप्त्यर्थम प्राप्त्यर्थं मम मम इच्छित इच्छित चिंतित चिन्तितो संकल्पित संकल्पितो मनोवांछित मनोवाञ्छितो सर्व सर्व मनोकामना मनोकामना परिपूर्ण परिपूर्ण फल फल प्राप्त्यर्थम प्राप्त्यर्थं मम मम जन्मोजन्मी जन्मो जन्मि अखंड अखण्ड गुरुभक्ती गुरुभक्ति चरणकमल चरणकमल सेवा सेवा भाग्य भाग्य लाभ लाभ प्राप्त्यर्थम प्राप्त्यर्थं मम मम सहकुटुंब सहकुटुंब सहपरिवार सहपरिवार श्री स्वामी श्री समर्थ स्वामी समर्थ महाराज महाराज देवतः देवतः संपूर्ण संपूर्ण अनुग्रह अनुग्रह कृपा कटाक्ष कृपा कटाक्ष आशीर्वाद आशीर्वाद प्राप्त श्रद्धा अंतकरणेन अंतकरणेन तन मन धन मन तन मन तनपूर्वक तनपूर्वक यथा ज्ञानेन यदा ज्ञानेन यथाशक्त्या यदा शक्त्या यथा मिलित यदा मिलित उपचारे उपचारे द्रव्यै द्रव्ये ध्यानावाहनादि ध्यान आवाहनादि। ಗುರು, ಗುರು, ಪರಂ ಗುರು, ಪರಂ ಗುರು, ಪರಮೇಷ್ಠಿ ಗುರು, ಪರಮೇಷ್ಠಿ ಗುರು, ಪರಾತ್ಪರ ಗುರು, ಪರಾತ್ಪರ ಗುರು, ಸದ್ಗುರು, ಸದ್ಗುರು, ಶ್ರೀ ಸ್ವಾಮಿ ಸಮರ್ಥ, ಶ್ರೀ ಸ್ವಾಮಿ ಸಮರ್ಥ, ಮಹಾರಾಜ, ಮಹಾರಾಜ್, ದೇವತಃ, ದೇವತಃ, ಮೂಳ, ಮೂಢ, ಚರ್ಮ ಪಾದುಕಃ, ಮೂಲ ಚರ್ಮ ಪಾದಕಃ, ಪಂಚಾಮೃತ, ಪಂಚಾಮೃತ, ಮಾಯಾಂತರ ಪ್ರಸನ್ನೇ ದ್ವಿಧಾತ್ರಿ ವಿಘ್ನಾನ್ ನಾಶಮಾಯಂತು ಸರ್ವಾಣಿ ನಾಯಕಃ ಕಲಶಸ್ಯ ಮುಖೇ ವಿಷ್ಣುಕಂಠೆ ರುದ್ರ ಸಮಾದೃತಾಃ ಮೂಲೆ ತತ್ರ ಸ್ಥಿತೋ ಬ್ರಹ್ಮ ಮಧ್ಯೆ ಮಾತೃಗುಣಾದೃತಾಃ ವೃಕ್ಷೋದೋದಾಗ್ರಾ ಸರ್ವೇ ಸ್ಮೃತಿದ್ವಃ ವಸಂತಪತಿ ವರುಣಾಯ ನಮಃ ವಾರುಣಾಯ ನಮಃ ಸಕಲ ಪೂಜಾರ್ತೆ ಗಂಧಾಕ್ಷತೆ ಪುಷ್ಪಂ ಸಮರ್ಪಯಾಮಿ. ಹರಿದ್ರಾ ಸ್ವರ್ಣಾಭರಣಾಭಾಂ ಸರ್ವ ಸೌಭಾಗ್ಯದಾಯಕಂ ಹರಿದ್ರಂ ದೇವಿ ತ್ವಂ ಚೂರ್ಣ ಸಂಯುಕ್ತಂ ಕುಂಕುಮಂ ದಾಯಕಂ ಕುಂಕುಮಂ ಸಮರ್ಪಯಾಮಿ. ಗ್ರಹ ವೈ ಪ್ರತಿಷ್ಠಾಸು ಪ್ರತಿಷ್ಠಿತಮಸ್ತು ಉತ್ತಮಾಂ ಪ್ರತಿಷ್ಠಿತಮಸ್ತು. ಅಕ್ಷತಾ ಸಂಡುಲ್ಯಾ ಶುಭ್ರಾ ಕುಂಕುಮಿನ್ ವಿರಾಜಿತಾಃ ಮಯೋದುಭ್ಯಂ ದಾಸದೇವ ಅಕ್ಷತಾಂ ಸಮರ್ಪಯಾಮಿ. ಯುವಾ ಸ್ವಾಸ ಪರಿತ ಆಗಾಸೌಶ್ರಯಾನ್ ಭವತಿ ಜಾಯಮಾನಃ ತಂದಿರಾಸಕನಂದಿ ವಸ್ತ್ರಂ ಸಮರ್ಪಯಾಮಿ. ಗಂಧದ್ವಾರಾಂ ದುರಾದೃಶಾಂ ನಿತಿ ಪುಷ್ಟಾಂಗ್ರೇಷ್ಣಿಮ್ಮಃ ಈಶ್ವರಿಂ ಸರ್ವಭೂತಾನಾಂ ನಾಮಿಹೋಪೋ ವಹೇದ್ರಿಯಮ್ಮ ಕಾಂಡಾದ ಕಾಂಡಾದ ಪರ್ವಂತಿ ಪರುಷ ಪರುಷ ಪರಿಃ ಏವಾನೊಂದುರ್ವೇ ಲಕ್ಷ್ಯಮ್ಮ ಏಕಂ ನಿತ್ಯಂ ವಿಮಲವಚಲಂ ಸರ್ವದೇ ಸಾಕ್ಷಿಭೂತಂ ಭಾವಾತೀತಂ ಭಾವಾತೀತಂ ತ್ರಿಗುಣರಹಿತಂ ಸದ್ಗುರುಂ तं ನಮಾಮಿ. ಶಾಂತಾಕಾರಂ ಭುಜಗಶಯನಂ ಪದ್ಮನಾಭಂ ಸುರೇಶಂ ವಿಶ್ವಾಧಾರಂ ಗಗನಸದೃಶಂ ಏಕವರ್ಣಂ ಶುಭಾಂಗಂ ಲಕ್ಷ್ಮೀಕಾಂತಂ ಕಮಲನಯನಂ ಯೋಗಿಭಿರದಾನ್ನಗಮ್ಯಂ ವಂದೇ ವಿಷ್ಣುಂ ಭವಭಯಹರಂ ಸರ್ವಲೋಕೈಕನಾಥಂ. ಓಂ ಸಹಸ್ರಶಿರ್ಷಾ ವೃಯಾಃ ಸಹಸ್ರಾಕ್ಷ ಸಹಸ್ರಪಾದ ಭೂಮಿಂ ವಿಶುಧೋ ರತ್ವಾಃ ಅತ್ಯತಿಷ್ಠದಿಶಾಂಗುಲಂ. ಓಂ ಹಿರಣ್ಯವರ್ಣಾಮರಣಂ ಸುವರ್ಣ ರಜತಸ್ರಜಾ ಚಂದ್ರಾಮಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ ಜಾತವೇದೋ ಮಾವಹ. ಸುವರ್ಣಪಕ್ಷಾಯ ವಿದ್ಮಹೇ ಪಕ್ಷಿರಾಜಾಯ ಧೀಮಹಿ ತನ್ನೋ ಗರುಡ ಪ್ರಚೋದಯಾತ್. ಲಕ್ಷ್ಮೀ ಸಹಿತ ನಾರಾಯಣಾಯ ನಮಃ. ಆವಯಾಮಿ. ಸ್ಥಾಪಯಾಮಿ ಪೂಜಯಾಮಿ. ಓಂ ವೇದಾತ್ಮನಾಯ ವಿದ್ಮಹೇ ಹಿರಣ್ಯಗರ್ಭಾಯ ಧೀಮಹಿ ತನ್ನೋ ಬ್ರಹ್ಮ ಪ್ರಚೋದಯಾತ್. ಆವಯಾಮಿ. ಪುಸ್ತಕಪ್ರಿಯಾಯ ವಿದ್ಮಹೇ ವೀಣಾಹಸ್ತಾಯ ಧೀಮಹಿ ತನ್ನೋ ಸರಸ್ವತಿ ಪ್ರಚೋದಯಾತ್. ಹಂಸಾಯ ವಿದ್ಮಹೇ ಪರಮಹಂಸಾಯ ಧೀಮಹಿ ತನ್ನೋ ಹಂಸ ಪ್ರಚೋದಯಾತ್. ವೇದಪುರುಷಾಯ ನಮಃ ವೇದಲೋಕಾಯ ನಮಃ ಬ್ರಹ್ಮಲೋಕವಾಸಿನ್ಯೇ ನಮಃ. ಆವಯಾಮಿ ಸ್ಥಾಪಯಾಮಿ ಪೂಜಯಾಮಿ. ಓಂ ತ್ರಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿನಿಂ ಪುಷ್ಟಿವರ್ಧನಂ. ಉರ್ವಾರುಕಮೇಣ ವಂದನಾ ಮೃತ್ಯೋರ್ಮೋಕ್ಷೀಯಮಾಮೃತಾತ್. ಓಂ ಗೌರಿರ್ಮಿಮಾಯ ಸಲಿಲಾ ನಿತ್ಯಕ್ಷದೇಕದೀಪದೇ ಸಾ ಚತುಷ್ಪದೇಃ ಅಷ್ಟಾಪದಿ ನವಪದಿ ನವೋಷಿ ಸಹಸ್ರಾಕ್ಷರಾ ಪರಮ್ಯೋಮನ್. ಓಂ ತತ್ಪುರುಷಾಯ ವಿದ್ಮಹೇ ಚಕ್ರದುಂಡಾಯ ಧೀಮಹಿ ತನ್ನೋ ನಂದಿಕೇಶ್ವರ ಪ್ರಚೋದಯಾತ್. ಷಣ್ಮುಖಾಯ ವಿದ್ಮಹೇ ಮಯೂರವಾಹನಾಯ ಧೀಮಹಿ ತನ್ನೋ ಕಾರ್ತಿಕೆ ಪ್ರಚೋದಯಾತ್. ಕಾರ್ತಿಕೇ ಸಹಿತ ನಂದೀಶ್ವರಾಯ ನಮಃ. ಭೂವಾಶಂ ಗಡಗಸ್ತಮೀಭೂತ ಭೂತಗಣ ಸೇವಮಾನಮ್ಮಃ ಕೃತಾರ್ಧಾಂ ಯುಗ್ಧಾಂ ಕೃತಿತ್ಯಮೂರ್ತಿಡಂಬರೋ ವಿಲಸ್ತನ ಶರಣಮ್ಮಃ ನಿತ್ಯಂ ಓಂಕಾರ ರೂಪಿಣಮ್ಮ ಸಪ್ತಪರ್ವತಾಯ ವಿದ್ಮಹೇ ಭಂಡಾರ ಪ್ರಿಯಾಯ ಧೀಮಹಿ ತನ್ನೋ ಮಲ್ಲಾರಿ ಮಾರ್ಧಂಡ ಪ್ರಚೋದಯಾತ್. ಕುಂಡಲಿಕ ಪ್ರಿಯಾಯ ವಿದ್ಮಹೇ ವೇದಾಂಬರಧರಾಯ ಧೀಮಹಿ ತನ್ನೋ ಪಾಂಡುರಂಗ ಪ್ರಚೋದಯಾತ್. ಶ್ರೀ ಮಹಾಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮೀ ಮಹಾಸರಸ್ವತಿ ತ್ರಿಗುಣಾತ್ಮಿಕ ರಾಜರಾಜೇಶ್ವರಿ ಅಧ್ಯಶಕ್ತಿ ಕುಲಸ್ವಾಮಿನಿ ಕುಲದೇವತಾಭ್ಯೋ ನಮಃ. ಆವಯಾಮಿ ಸ್ಥಾಪಯಾಮಿ ಪೂಜಯಾಮಿ. మనోజం మారుతుల్యవేగం జితేంద్రియం బుద్ధిమత్తాం వరిష్టం వాతాత్మజవానముఖ శ్రీరామదూతం శరణం ప్రపద్యే. అంజనీగర్భసంభూతం వాయుపుత్రో మహాబలోః కుమార బ్రహ్మజాన తస్మై శ్రీ హనుమంతే నమః. హనుమ భీమ ముఖ్య ప్రాణదేవాయ నమః. ఆవయామి స్థాపయామి పూజయామి. ఓం రక్తాంగ రక్తవర్ణం పద్మనేత్రం సుభాజగంధాడో బీజమాలాః దండకమండల ధరకంఠ్యాకరక్షక త్రైగుణరహితః ತ್ರೈಲೋಕಬಾಲಕ ವಿಶ್ವನಾಯಕ ಭಕ್ತವತ್ಸಲ ನಾಥು ನಾಥೋ ದೀನ ದಯಾಳು ಕೊಲಿಗೆ ಶ್ರೀ ಸ್ವಾಮಿ ಸಮರ್ಥ ಅವತಾರ ಧಾರಕ. ಅವಧೂತ ಚಿಂತನ ಶ್ರೀ ಗುರುದೇವ ದತ್ತ ಸದ್ಗುರು ಶ್ರೀ ಸ್ವಾಮಿ ಸಮರ್ಥ ಮಹಾರಾಜ ಕಿ ಜಯ. ಆನಂದಕೋಡಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ರಾಜಾಧಿರಾಜ ಯೋಗಿರಾಜ ಪರಬ್ರಹ್ಮ ಅಕ್ಕಲಕೋಟ್ ನಿವಾಸೇ ಸದ್ಗುರು ಶ್ರೀ ಸ್ವಾಮಿ ಸಮರ್ಥ ಮಹಾರಾಜ ಕಿ ಜಯ. ವಿಷ್ಣವೇ ನಮಃ ವಿಷ್ಣವೇ ನಮಃ ವಿಷ್ಣವೇ ನಮೋ ನಮಃ. श्रीगुरुभ्यो नमः। हरि ओम्। पाद्योः पाद्यं समर्पयामि, सुपाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे आचमनिं समर्पयामि। ॐ केशवाय नमः, ॐ नारायणाय नमः, ॐ माधवाय नमः, ॐ गोविन्दाय नमः। सप्तगङ्गादिमहानदी स्नानं समर्पयामि। गङ्गा सिन्धु सरस्वते रेवा पयोष्णि नर्मदाः कावेरी शर्यो महेन्द्रधनया जर्मणवति वेदिकाः प्रावेत्रवती महासुरनदी ख्याता कया कण्डकीः पूर्णात् पूर्णजले समुद्रसप्तगङ्गादिमहानदी स्नानं समर्पयामि। अथ पञ्चामृतस्नानं। ॐ आप्याय स्वस्मृतदे विश्वतो सोमृष्णिं मह भवावाससङ्गते समभूतं देवर्षि पित्रो तृप्तिपयो ददामि देवे स्नानार्थं प्रतिकृतं मह। ॐ दधिग्रामण्णो कारिष्णुं जिष्णो रजस्वाजिनाः सर्भेः मुखाकरद्वृणायतारचन्द्रमण्डलङ्गासं सर्वप्रियं दधि स्नानं समर्पयामि। ॐ घृतं मे मिक्षे घृतमस्य योनि घृतो धृता घृतमस्वानुस्माधं आशं सुराणाम् आशं यज्ञं प्रतिष्ठितं मह। ॐ मुद्वातारुदाय मधुक्षरन्वेन्द्रवा माध्वीरमासन्धोषिनग्धो मधुपार्थिं वनस्पतिर्माध्वीरभुन्दनाः सर्वौषधिविषं स्नानार्थं प्रतिकृतं मह। ॐ स्वादुपवस्य दिव्याय जन्मनेः स्वादुइन्द्राय सुहितनाम्नेः साधुमित्राय वृणवायव्यक्षदण्डसम्भूतं दिव्यशर्करं हरिपं स्नापयामि। महाभक्।